यज्ञकृत्यग्नि यज्ञसाधनः यज्ञादयेव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकी नंदन स्रष्टा क्षितीशा पापनाशनः नंदकी चक्री शार्दधर्मागदाधरः रतांगपाणिरक्षोभ्य सर्वप्रहरणाय ओं नमः इति वनमाली गधिशाग्नि शंकी चक्री च नंदकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाशाग्नि शंकी चक्री च नंदकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षत ओं नमः इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्ना सहस्रकं दिव्यानामशेषेण प्रकीर्तितं या इदं शृणुया नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोममुद्रेजमानः वेदान्तको ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धौ चक्षुर्दक्षमाप्नुयात् धर्माद्यै प्राप्नुयात् धर्मं हतार्थे चाप्नुयात् कामानवाप्नुयात् कामे प्रजार्थे चाप्नुयात् प्रजां भक्तिमान्य सदोक्ताय श्रुतिसद्गतमानसः सहस्रं वासुदेवस्य वाङ्गामेकप्रवीतये यशः प्राप्नोति विपुलं याति तेजस्य विन्दति भवत्यरोगो बुद्धिमान् पररूपगुणान्वितः रोगात् मुच्यते रोगात् बद्धो मुच्येत बन्धनः भयात् मुच्येत भीतस्थो मुच्येतापन्नः दुर्ज्ञानतिरलज्जाशु पुरुषः पुरुषोत्तमः स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मध्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनं न वासुदेवमद्दानां शुभं विन्दते क्वचित्।